देखो जा दे दे। ठीक है, ठीक। देख रहे हो तो बाती जरा दांत से भर लो थोड़ा, वो ऐसे ये कर, सीधा सीधा कर, दांत ज़्यादा चाहिए पाँच हाथ दांत। उल्टा हो जाए। वही सीधा वही है, उल्टा हो। अभी घड़ी पहने संगवारी हो। ऐसे लगना भैया। अपन दबान ला घड़ी पहने दीदी है। ये डाले उल्टा हो कैसे दिन लेगी वैसे। वो डाले इसे लावे। ये सब जन है संगवारी। डाले तो उल्टा हो आग बाएं तरफ ऐसे घुमा के बदले जा। सब बाराती में से बैठे हैं संगवारी। एक तरफ महाराज आग बैठ गए हैं। कुछ नहीं। लिख दिन दे। तो काय ती लेखना का। चावल वही ला दे। हाँ, अब दे, अब दे। तो जल्दी। अल्लाह सब जन बर्थडे बता। सब जन भाई लोग के साथ। फैलाना रे, फैलाना रे। नाहकन दे, चलो रेड। हेलो गाइस। हाँ चलो, ठीक है। चला जल्दी आओ हुआ। सब चाय पी रहे हैं। चाय चाय डिस्पोजल फ्री, फ्री। महाराज चाय महाराज नहीं सुनाते में नहीं बोल। जय बोलिए वृंदावन बिहारी लाल की जय। राधे राधे। राधे राधे। सामने मरा। सब लोग वृंदावन बिहारी लाल की जय। कंठे मुक्तावली श्री विघ्नेश्वर करो हे। देवता माता कर्मा पुत्र तुरंत वर्षवाला परवा ग्राम जेवरा ओम पुत्र से श्री गंगा भोरेश्वरी प्रदादा प्रदेशी दादा श्री विश्राम के पिता राम देवताभ्यो नमः। ओम कन्या कर्म माता अनुप अनुपिता अनुप साहू कॉलोनी रायपुर क्षेत्र निवास स्थान दुर्गा देवताभ्यो नमो नमः। प्रथमोत्थापोचारहं करिष्ये। भगवान विष्णु मंगलम ध्वजा मंगलम पुण्डरीकाक्षो मंगलाय। गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरा साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। आखण्ड या शुक्राव्रतादिता मंडितकराया श्वेतपद्मा या ब्रह्माच्युत शंकर प्रभृति देवी सदा वन्दिता। बोलो बोलो बोलो। सप्तमुखा सुधा हरिधनु शंखो विषम चाम्बुदे रत्नानि चतुर्दशा प्रतिदिनं कुर्यात् सदा। बेला चाम्बुनिधि सभी नमस्कार कुर्वन्तु मंगलम कुर्यात् सदा मंगलम। ओम अद्य अस्मिन् दिवसे अस्यां रात्रौ यास्यं गोधूलिवेलायाम् अस्मिन् मंगलमण्डप अभ्यन्तरे स्वस्ति श्री नंदनंदन चरण कमल भक्तानुराग धर्ममूर्ति धर्माय अवतार साहू तस्य पुत्रोऽयं धनसाय साहू तस्य पुत्रोऽयं प्रेम साहू तस्य पिता प्रेम साहू कन्या स्वरूपाय लक्ष्मी तस्य पुत्री द्वितीय पुत्री स्वरूपाय कुमारी हीना साहू अमुक वेदांत अंतर्गते अमुक शाखा अंतर्गते अमुक पुत्रस्य अमुक गोत्रस्य अमुक प्रवरस्य एते जट से प्रवरस्य श्रवणम प्रपौत्रीयम पौत्रीयम पुत्रीयम सौभाग्य कांक्षी प्रयत्पाणि शरणं प्रपद्ये स्वस्ति संवादेषु हरियाणा द्विध्यवर कन्यो मंगलम मस्तां वरः चिरंजीव भूयात् वरः चिरंजीव भूयात् कन्या सावित्री भूयात्। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुण्डरीकाक्षो कन्या पत्नी। शरण्ये त्र्यम्बिके गौरी। नगर गांव निवासी अमुक इष्ट देवता माँ कर्मा माता इष्ट देवता कुल देवता भगवान शंकर तस्य श्रीमद रमारमण पादार मृगायमान सदाचारा हेमा साहू अमुक वेद अंतर्गते ब्रह्मास्तं वर चिरंजीवी भूयात् कन्या सावित्री भूयात्। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुण्डरीकाक्षो मंगलाय हर हर महादेव। यार में थोड़े घर जायला लगी ताजा रात। अरे मोर। बोलो लक्ष्मी नारायण भगवान की जय। ऐसे उतना खुश रहता है जीवन। बात उसकी हृदय में क्या गुजरता है, क्या दिखता है। एक माँ जो है अपनी पुत्री का कन्यादान करता है और उसके हृदय में क्या गुजरता है और वो अपनी संधियों से क्या कहती है, क्या आग्रह करती है कि मैंने अपनी इस कन्या को किस तरह से पाला है, किस तरह से इसको संस्कार दिया है। ये मेरी कन्या है, ये बहुत भोली है, बहुत सुकुमारी है, इससे गलती बहुत होगा, है ना। वो अपनी संधि से आराधना करता है, प्रार्थना करता है, हे संधि महाराज, मैंने अपनी इस कन्या को बहुत लाड प्यार से, इसलिए क्या यह कन्या रूपी रत्न तुम्हें मैं आज समर्पित करती हूँ। यानी कि पूरा परिवार कहता है क्या, यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। हम सबके हृदय का यह टुकड़ा लो आज समर्पित करते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। माँ की ममता का सागर यह है, पिता की आँखों का तारा। ये माँ की ममता का सागर यह है, पिता की आँखों का तारा। कैसे बतलाएं आज तुम्हें, इस लाड़ प्यार से है पाला। तुम द्वार हमारे आए हो, तुम द्वार हमारे आए हो, क्या सेवा कर सकते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। इस घर की भी नील कमल में ये, इस घर के नील गगन में ये एक शरद पूनम की चंदा है। अब तक ये जान नहीं पाए कि इस पर अधिकार तुम्हारा है। लो हाथ में इसका हाथ आज यह करबद्ध निवेदन करते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। इससे कुछ भूल बहुत होगी, यह भोली है सुकुमारी है। इससे कुछ भूल बहुत होगी, यह भोली है सुकुमारी है। इसका अपराध क्षमा करना, एक माँ की राज दुलारी है। अपनी कुटिया की ये शोभा, ये बरबस अर्पण करते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। भाई से आज बहन बिछड़ी, माँ से बिछड़ी माँ की ममता। बहनों से आज बहन बिछड़ी, अब आज तुम्हारी है माँ। अब आज से है तुम्हारी ही ना। ये आज पिता कहलाने का अधिकार समर्पित करते हैं। ये कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। जिस दिन इसका जब जन्म हुआ, न ढोल बजी न सहनाई, पर आज विदा के अवसर पर इनके घर बजती सहनाई। यह समझ समझ कर मन ही मन ये हर क्षण रोया करते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। यह कन्या रूपी रत्न तुम्हें हम आज समर्पित करते हैं। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थ साधिके, शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। सावित्री सत्यभामा हिमगिरी तन्यांद्रोति जांड्या, लोया मुद्रा सुभद्रा क्षितिरितिं दितिरितिं कमला रेवती रुक्मणिं चारंभा मैना यशोदा सुधरिवनिता कटवीमाणपुत्र्यं सौभाग्यं पुत्रलाभं सकलशुभं करे मंगलपातु नित्यमं। गौरी सितकमलासना भगवती सीता उर्मिला मांडवी गायत्री च रमा रमा गिरिसुता बागेश्वरी रेणुका गंगा जहन सुता सची सुरप्रिया कीर्ति अनसोया सुधा देव्यादि समस्त पूज्य सदा कुर्वन्तु सदा मंगलम, कुर्यात् सदा मंगलम। अद्यस्मिन् दिवसे अस्यां रात्रौ अस्ति गोधूलिवेलायाम् अस्मिन् मंगल मंडप अभ्यंतरेण स्वस्ति श्रीमद् रमारमण पादारविंद मृगायमान सदाचारा चरण सभा सिंगार सद्विद्या विनोद विचार चातुरी। 30-35 हो जाए तो काफ़ी हो जाए। हेलो, चलिए कन्या 15 मिनट में मोरो हो जाए, काम चला। कौन सा? 7-8%। काम चला। एक भाइयों का एक भाई भी हो। बांगा पानी से हटा दे थोड़ा। ये साइड कर लो। देखो संकल्प करके बिल्कुल। काला है। ठीक है। लुटा है नया सांबा का लुटा है, सांबा लुटा है, ठीक है। नया ना नया बोलो लक्ष्मी नारायण भगवान की जय, बोलो लक्ष्मी मैया की जय। तस्या परमं शक्ति ज्योतिर्कृष्णेव हि मिदीरिते सर्वावस्थां गता देवी स्वात्मभूतानुपायिनि अहं तं ब्रह्मतस्य सोऽस्मि सनातनी। जल ले लो, उसमें दूध वगैरह डालो, दूध गंगा जल। ओम विष्णुवे नमः, ओम विष्णुवे नमः, ओम विष्णुवे नमः। पुराण पुरुषोत्तमाय ओम अद्य शुभ संवत्सरे ओम शुभ संवत्सरे काल युक्ताय नाम संवत्सरे भारत वर्षे भरत खंडे जम्बू दीपे नर्मदायां दक्षिणे भागे ब्राह्मणों द्वितीय अपराधेन प्रहार्देन श्री श्वेत 12 कल्पे सप्तमे वैस्मन मंतरे अस्मंतरे अष्टाविंशति कलियुगे कलि प्रथम चरणे जम्बूद्वीपे भरतखंडे छत्तीसगढ़ प्रदेशे प्रांत अंतर्गते अमुक मासे माघ मासे अमुक पक्षे शुक्ल पक्षे अमुक तिथ्यां दशमी तिथ्यां अमुक वासरे, आज कौन दिन है? शुक्रवासरे, अमुक वासरे शुक्रवासरे शुभ पुण्यतिथ्यां दशमी पुण्यतिथ्यां मम इह जन्मानि जन्मांतरे मनसा वाचा कर्मणा ज्ञात अज्ञात सकल दोष शांतर्थ समस्त पितर पितृणाम निरति सानंद ब्रह्मलोक वाप्तादि श्रुति स्मृति प्राणोक्त फल प्राप्तार्थ अनेन वरेण अस्याम कन्याम उत्पादिश मान संतप्तः मयः सह श्री लक्ष्मीनारायण प्रीत्यर्थ स्वस्तिन श्री श्री नंदनंदन चरण कमल अनुरागी निजकुल कलिका स्वकीय गोत्राय, वर के गोत्र के नाम ले, वर के नाम ले तो हाँ ठीक है, वर का नाम लो, गोत्र के नाम ले लिए, कन्या का नाम लो, अपन नाम ले, गोत्र के नाम ले, तो पिताजी के नाम ले, पिताजी के नाम ले, गोत्र के नाम ले, ओखर पिता के नाम ले, ओखर पिता के नाम ले, ओखर पिता के आने तोर बाबा के, हाँ हाँ ओखर गोत्र के नाम ले, कन्या पक्ष का गोत्र हो गया पूरा, तीनों हो गया, अपन नाम ले, अपन गोत्र के नाम ले, कन्या के नाम ले, कन्या के गोत्र के नाम ले। सा कन्या श्री लक्ष्मी स्वरूपणी नारायण स्वरूपाय, वर का नाम लो। स्वस्तिन श्री आयुष्मान चिरंजीवी, वर का नाम लो, वर के गोत्र का नाम लो, वर के पिता का नाम लो, गोत्र का नाम लो, उसके पिता का नाम लो, गोत्र का नाम लो। हो गया। सस्वर नारायण स्वरूपाय, बोलो नारायण स्वरूपाय मम कन्या, मेरे कन्या है ना, मम कन्या काय स वस्त्राय इमाम कन्या यथाशक्ति अलंकृताम प्रजापति देवता प्रजा सृष्टि हेतुवे तुभ्यम मह संप्रदेत, मैं आपको दे रहा हूँ, आप ग्रहण कीजिए। बोलिए नारायण भगवान की जय। जल का बंदल चल रहा, जल डाल के ओम विश्वे नमः, विश्वे नमः, विश्वे नमः। पुराण पुरुषोत्तमाय। ओम अद्य शुभम संवत्सरे कालयुक्तानां संवत्सरे भारतवर्षे भरतखण्डे जम्बुद्वीपे नर्मदायां दक्षिणे भागे ब्राह्मणोति द्वितीय प्रौढे श्रीसेद्वाराह वैश्वन्मन्तरे अष्टादशतमे युगे कलयुगे कलिप्रथम चरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे छत्तीसगढ़ प्रदेशे छत्तीसगढ़ प्रांतांतर्गते अमुक मासे माघ मासे अमुक पक्षे शुक्ल पक्षे अमुक तिथ्यां दशमी तिथ्यां अमुक वासरे शुक्रवासरे सुपूर्णतिथ्यां दशमी सुपूर्णतिथ्यां मम ये जन्मानि जन्मांतरे मनसा वाचा कर्मणः ज्ञाता ज्ञात अज्ञात सकल दोष शांत्यर्थ समस्त पितर पितृणाम निरति सानंद ब्रह्मलोक वप्तादि श्रुति स्मृति प्राणोक्त फल प्राप्तार्थ अनेन वरेण अस्यां कन्याम उत्पादिष्यम मा संतप्त्यां मन्यम सह श्री लक्ष्मी नारायण प्रीत्यर्थे स्वस्ति श्री श्री नंदन नद नंदन चरण कमल अनुरागी निज कुल कमल कृत का स्वकी गोत्राय। कन्या का नाम लो, कन्या के गोत्र का नाम लो। सा कन्या श्री लक्ष्मी नारायण स्वरूपाय स्वस्ति श्री, वर का नाम लो, वर के गोत्र का नाम लो, है ना, इत्यादि। सा अलंकार का है। सा वस्त्रा इमाम कन्या यथाशक्ति अलंकृता प्रजापति देवता प्रजा दृष्टि हैत्रेम तुभ्यम मा संप्रदेत। बोलिए नारायण भगवान की जय, बोलिए जगदीश्वर भगवान की जय। हरि ओम। विष्णु विष्णु श्रीमद्भागवत महापुरुष से ब्राह्मणोति द्वितीय प्राधे श्री श्वेतवारागल वैश्वन मंतरे अष्टाविशंतमी युगे कलयुगे कलि प्रथम चरणे जम्बुद्वीपे भरतखंडे भारतवर्षे छत्तीसगढ़ प्रदेशे रायपुर नगरे अध्यक्ष तुलसी नगर ग्रामे अमुक नाम संवत्सरे कालयुक्ताय नाम संवत्सरे अमुक मासे माघ मासे अमुक पक्षे शुक्ल पक्षे अमुक तिथ्यां दशमी तिथ्याम अमुक वासरे शुक्रवासरे ओम अद्य मम सकल कष्ट निवार्थाय सर्वबाधा भस्मनार्थ धर्मार्थ काम मोक्ष फल प्राप्त मम इमाम कन्या तुभ्यम संप्रदे। बोलिए नारायण भगवान की जय, बोलिए जगदीश्वर भगवान की जय, बोलिए राधा रमण भगवान की जय। चलो आप वर के हाथ में दे दो। बोलिए जगदीश्वर भगवान की जय। धागा नहीं होए ना अभी दे रहे लगी। टाइप से का अरे हाँ टाइम लगे नहीं बने में टाइप से करके मैं नहीं, सी चार्जर है भैया।